नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौवसाहूणम् यस्य स्वयं स्वभावाप्ति प्रभावे कृत्स्नकर्मणः तस्मै संज्ञानरूपाय नमोस्तु परमात्मने। पंच परमेष्ठी भगवान की जय। देवादिदेव श्री 1008 ऋषभ देव भगवान की जय। परम पूज्य आचार्य प्रवर श्री विद्यासागर जी महाराज की जय। परम पूज्य आचार्य श्री समय सागर जी महाराज की जय। परम पूज्य श्रवण श्री सुदासन राधेश्याम जी। अस्तु विगत कक्षायां वयं एकक्षणम् आचार्य प्रवराणां पद्यं वदामि अनन्तरं पाठं पठामः। आचार्य गुरुवरः लिखितवन्तः मोह दुखों का मूल है धर्म सुखों का स्रोत मूल्य तभी पीयूष का जब हो विष से मौत। अर्थात मोह दुःखस्य मूलम् अस्ति दुःखस्य कारणं किम् अस्माकं मोहः पुनः सुखस्य स्रोतः अस्ति धर्मः धर्मः एव सुखस्य कारणं भवति। आचार्यः वदन्ति संसारे पीयूष माने अमृत का महत्व तभी है जब विष से हानि होती है, विष से मृत्यु होती है, तब अमृत का महत्व समझ में आता है, उससे पहले समझ में नहीं आता है। एवमेव ये मोह संसार का जो है तब समझ में आता है, ये धर्म का महत्व तब समझ में आता है जब मोह के कारण हम बहुत ज्यादा व्यथित हो जाते हैं। अस्तु पश्यामः गतदिने वयं भूतकालिकक्रियायाः विषये अध्ययनं कृतवन्तः। आसीत् आस्ताम् आसन् आसीः आस्तम आस्त आसम आस्व आस्म माने ऐसा था, कोई भी, मैं ऐसा था, अहम पूर्वम छात्रः आसम, अहम पूर्वम बालकः आसम। एवं वयम् एतेषाम् अस् धातोः भूतकालिक प्रयोगाणाम् अध्ययनं ज्ञातवन्तः। अहम् अभ्यासाय एतत् दत्तवान्, तत्र लेखनाय बहवः लिखितवन्तः, समीचीनं लिखितवन्तः, तत् नास्ति संशयः एव। पुनः अनेकेषां जनानां पार्श्वे पुस्तकं प्राप्तम् एव, तत्र उत्तरमाला अपि एकस्मिन् पुस्तके अस्ति, पुस्तकमध्ये, ततः अपि भवन्तः स्वकीय उत्तराणि परीक्षितुं शक्नुवन्ति। अन्येषां पार्श्वे अपि पुस्तकम् आगमिष्यति, अतः चिन्ता नास्ति। उत्तरवदनस्य अपेक्षा यदि भवति चेत् अवश्यं सूचयन्तु, अहं वदिष्यामि। पुनः अग्रे वयं चलामः, किमपि अद्य नूतनं प्रयोगमपि करिष्यामः कक्षायाम्, इतोपि अस्माकम् अभ्यासाय। पश्यन्तु, ध्यानेन पश्यन्तु, एषा जन्तुशाला अस्ति। जन्तुशाला इति वर्तमानकाले वयं चिड़ियाघर इति वदामः हिंदी भाषायां, अथवा प्राणी संग्रहालय, प्राणी संग्रहालय, प्राणी संग्रहालय अपि भवति, अनेके शब्दाः भवन्ति। अत्र जन्तुशाला इति शब्दः उच्यते। पश्यन्तु, एकः छात्रः, एषः जनः अस्ति, बालकः, सः जन्तुशालां गतवान्, पुनः गृहम् आगतवान्। जन्तुशालायां सः बहून् पशून् दृष्टवान्, विविधप्रकारान् पशून् दृष्टवान्। तत्र कः कः आसीत् इति इदानीं सः चिन्तयति, अहं जन्तुशालां गतवान्, तत्र जन्तुशालायां कः कः आसीत्, सः चिन्तयति। जन्तुशालायां मयूरः आसीत्, है ना, ये सोच रहा है बालक। अहो, सः अनृत्यत्, ध्यानेन, आसीत् पुनः सः किम् अकरोत्, सः अनृत्यत्।
जंतुशालायां सिंहः आसीत्। अहो सः अगर्जत, गर्जनां कृतवन्ति, सः अगर्जत। जंतुशालायां वानरः आसीत्, सः आरोहत्, उपरि वृक्षस्य उपरि वृक्षम् आरोहत् इति। जंतुशालायां हरिणः आसीत्, सः अधावत्। जंतुशालायां हरिणः आसीत्, सः अधावत्। अस्तु, जंतुशालायाम् अश्वः आसीत्, सः अखादत्। उपरि चित्राणि सन्ति, एतेषु दृश्यते एव, मयूरः नृत्यति, सिंहः गर्जति, पुनः वानरः आरोहति, हरिणः धावति, पुनः अश्वः खादति। तर्हि सः तु गृहम् आगतवान् बालकः, सः चिन्तयति एवम् एवम् अभवत्, पूर्वस्मिन् काले एवम् एवम् अभवत्। अग्रे पश्यामः। का अर्थ क्या हुआ यहाँ पे? अनृत्य हाँ, यानी नृत्य नहीं कर रहा था या कर रहा था? एक्चुअली भूतकाल में अ जोड़ा जाता है। आसीत में भी हमने आ जोड़ा है, लेकिन वो अ और अ मिलके आ हो गया, इसलिए हमको दिख नहीं रहा था। अस्थि में भी जो है ना, ऐसा वहां प्रयोग था। एवं एवं अत्र अनृत्यत, अगर्जत, आरोहत, ऐसा करके यहाँ पर हमको ध्यान रखना है। भूतकाल में एक प्रत्यय जुड़ जाता है अ, और फिर आगे इसके रूप आएंगे ही। तो जो भी कार्य है उसमें अपठत, अचलत, अनमत, इस तरह से प्रयोग होंगे। हाँ, पश्यन्तु, अत्र प्रयोगाः सन्ति अनृत्यत, अगर्जत, आरोहत, अधावत, अखादत। भैया जी एक शब्द का अर्थ बता दीजिए किसी एक का। हाँ, जंतुशाला में मोर था, वह नाचा या उसने नृत्य किया। जंतुशाला में शेर था, उसने गर्जना की, वह दहाड़ा, है ना। जंतुशाला में बंदर था, वह हाँ, पर चढ़ा, उसने। बस बस भैया जी इतना ठीक है, हफ्ते में समझ में आगे की अर्थ क्या है उसका। हाँ, एक क्षण। हाँ, जय जगन भैया, दीदी वंदना। आम पश्यामः अग्रे। भाई साहब, इसका ऐसा अर्थ नहीं ले सकते क्या कि जंतुशाला में मोर था और वह नाच रहा था? ऐसा नहीं ले सकते? तदपि भवितुं शक्नोति, परंतु अग्रे वयं चलामः तर्हि इतोपि भविष्यति स्पष्टम। ऐसा है कि उसमें कंटिन्यूअस, आप जिसको अंग्रेजी में बात करेंगे तो पास्ट कंटिन्यूअस टेंस का यूज कर रहे हैं, और हम यहाँ पास्ट सिंपल सिखा रहे हैं। भैया जी एक जी। पूछना था, आरोहत है ना, तो हाँ आरोहत में फिर हाँ, अआरोहत नहीं इसमें होगा? एक्चुअली आरोह जो है वो धातु ही है मूल, और उसमें अ जोड़ दिया तो अ धन आ बराबर आ ही कहलाएगा। आरोहत नहीं बोलते हैं उसको, फिर है ना, आरोहत ही बोलते हैं। प्रश्नः समीचीनः अस्ति, अर्थात भवती ध्यानेन पठति। शोभना। भैया जी आम। तो आगे जो वर्ड लगता है उसको उपसर्ग बोलते कि प्रत्यय बोलते? देखिए, संस्कृत भाषा में और हिंदी भाषा में बड़ा अंतर है ना। हम जी लोग यद्यपि उपसर्ग पहले ही लगता है, लेकिन जी। ये उपसर्ग नहीं है। वहाँ 22 उपसर्ग संस्कृत भाषा में कहे गए हैं। प्र, परा, अपसम, अनु, अव, निस, निर, दुस, दुर, वी, यांग, नी, यदि, अपि, उत, सु, उत इत्यादि, ये 22 उपसर्ग होते हैं। वो भिन्न है, वो धातु के मूल रूप में नहीं जुड़ते हैं। वो तो जी और भी इन प्रत्ययों के अलावा भी जुड़ेंगे। ये प्रत्यय हैं एक तरह से, और ये आगम है, प्रत्यय हैं, आदेश हैं, इस तरह से विभिन्न टर्मिनोलॉजी आएगी। लेकिन उतना डीप में मैं नहीं जा रहा हूँ अभी। सामान्य से समझ लें कि भूतकाल के रूप ऐसे बनते हैं। जी जी। ठीक है, आगे फिर और अगर अपेक्षा समझेंगे हम लोग, उचित समझेंगे, तो फिर व्याकरण का अध्ययन भी करेंगे। अभी हम भाषा सीख रहे हैं, अथवा सामान्य व्याकरण सीख रहे हैं, रूप सीख रहे हैं उसको, है ना। शेष सूत्र इत्यादि नहीं सीख रहे हैं। अस्तु, पश्यामः, ध्यानेन पश्यन्तु। खादति, अखादत्, वर्तमाने खादति इति भवति, भूतकाले अखादत्, अर्थात ती में से ती हट गया, हलंत बचा, और शुरू में अ जुड़ गया, ऐसा समझ लीजिए ना। अखादत। वदति, अवदत। अस्तु,
अहं वर्तमानरूपं वदामि, भवन्तः सर्वेपि भूतकालिकरूपं वदन्तु। खादति, अखादत् अखादत्, वदति, अवदत् चलति, अचलत् अचलत् हसति, अचलत् नयति, अनयति अनयत् क्रीडति, अक्रीडत् क्रीडति, पश्यति, अपश्यत् हरति, अहरत् आहरत्, मिलति, अमिलत् अमिलत्, पिबति, अपिबत् अपीबत्, स्मरति, अस्मरत् अस्मरत्, त्यजति, अत्यजत् अत्यजत्, भवति, अभवत् अभवत्, तिष्ठति, अतिष्ठत् अतिष्ठत्। स्पष्टमस्ति शोभनम्। एवमेव अत्र इतोपि सन्ति। इदानीम् अहम् अवसरं ददामि एकस्मै सः वदिष्यति, सा वा वदिष्यति। जबलपुरतः सरोज महोदया, पञ्चवाक्यानि, पञ्चशब्दान् वदतु। कृपया मौनं त्यजतु, समयस्य उपयोगं करोतु। शीघ्रमेव। सरोज महोदया जबलपुरतः। न, सा न हम बोले क्या भाई साहब? नास्ति चिन्ता, सा न शृणोति। वदतु, भवती वदतु विजया महोदया। जी प्रणाम करती हूँ। रचयति, अरचत, पतति, अपतत, वसति, अवसत, पचति, अपचत, पठति, अपठत। प्रणाम भाई साहब, दीदी वंदना। पश्यतु, रचयति इत्यस्य अरचयत्। भाई साहब मैंने गलत बोला क्या? भवती एक मिनट। अरचत इति रचयति, उक्तवती। अरचयत, जी तथा अरचयत अरचयत्। जी। आचार्य विद्यासागर मुनिराजः मूकमाटीम् अरचयत्। अस्तु, प्रयोगमपि ज्ञास्यामः, चिन्ता नास्ति। अग्रे वदति अत्र यस्य नाम पूर्वं न आगच्छति तथा वदामि। ज्योति महोदया। आं वदतु। नृत्यति अनृत्यत्, बसति अबसत्, स्थाप्यति अस्थाप्यत्, मार्यति अमार्यत्, ताड्यति अताड्यत्, मध्ये भवती एकं तत् न उक्तवती। गायति अगायत्। अस्तु, 25 जातानि। अग्रे वदति। भैया जी हम बोले। वदतु, कः वक्तुमिच्छति? अंजु महोदया? अनिता महोदया लुधियानातः, वदतु। पाठयति अपाठयत्, दर्शयति अदर्शयत्, चिन्तयति अचिन्तयत्, सूचयति असूचयत्, चोरयति अचोरयत्, योजयति अयोजयत्। अयोजयत्। पश्यन्तु, अद्य वयं भूतकालिक क्रियापदमपि ज्ञातवन्तः। 31 क्रियापदानि अत्र सन्ति। 31 क्रियाएं यहाँ हैं और हम लोगों ने उनके रूप बनाना सीख लिए। अस्माकं एतस्य भाषायाः वैशिष्ट्यमस्ति, एकं नियमं जानीमः तर्हि सहस्रं शब्दनिर्माणं भवति। सहस्रशब्दानां निर्माणं तत्र भवितुं शक्नोति। अतः बहु विशिष्टा एषा भाषा। आयन्तु, अग्रे वयं चलामः। अत्र वाक्यप्रयोगे प्रयोगरूपेण वयं जानीमः, तत्र धातुरूपं जानीमः। पश्यन्तु, बालकः पुस्तकं पठति इति वर्तमानकाले सः करोति, परन्तु पूर्वं पठितवान् चेत् बालकः पुस्तकम् अपठत्। सरलमस्ति खलु? बालिका पत्रं लिखति, बालिका पत्रम् अलिखत्। पश्यामः, एवमेव अग्रेपि वक्तव्यं, वाक्यप्रयोगः करणीयः। पच्मि, 1-2 वाक्यानि अहं वदामि। वदतु। भैया जी मैं बोलूं? वदतु साधना महोदया, संस्कृतेन पृच्छतु। अहं वदामि। भैया जी अहं वदामि। अहं वदानि। वदानि, लोट् अहं लकारे। वदामि।
स्वीकार पृच्छतु अहं वदामि वदतु भवान् श्लोक वदति बाल्ये भवान् श्लोकम् अवदत् आम् सा फलरसं पिबति सा फलरसम् अपिबत् एषः घटीं पश्यति एषः घटीम् अपश्यत् अध्यापकः पाठं पाठयति अध्यापकः पाठम् अपाठयत् आम् माता शाकं कर्तयति माता शाकम् अकर्तयत् अकर्तयत् उत्तमं शाकं कर्तयन्ति भवन्तः सर्वेपि भवत्यः सर्वेपि सर्वाः अपि कर्तयन्ति एव तर्हि प्रयोगः माता शाकम् अकर्तयत् अद्य भवत्सोऽपि सर्वाः अपि तथा कृत्वा स्युः आयन्तु अग्रे कविता महोदया वदति जय जनिर्घातः सा कार्यालयं गच्छति सः कार्यालयम् आगच्छत् आम् भक्तः देवान् नमति भक्तः देवान् अनमत् पुष्पं शुष्यति पुष्पम् अशुष्यत् आम् सेवकः लताः सिञ्चति सेवकः लता असिञ्चत् आरक्षकः चोरं ताडयति आरक्षकः चोरम् अताडयत् फलम् अत्र पतति फलम् अत्र अपतत् आम् शोभनम् अत्र इतोपि अहं वक्तुम् इच्छामि एक मिनट भैया वाक्यानां जी, ये पुष्पम शुष्यति मतलब सूखना होता है ना, शुष्यति आम् मतलब? तदेव अस्तु पश्यन्तु अस्माकम् अनुमानज्ञानम् अपि शनैः शनैः वर्धिष्यते वयं अहम् अद्य मम कक्षायाम् एकं वाक्यम् उक्तवान् छात्रे तत् विद्यालये यदा पाठयामि स्म बहु सुन्दरं वाक्यम् अहम् उक्तवान् वयं भारतीयाः स्मः अस्माकं पूर्वजाः संस्कृतं वदन्ति स्म प्राकृतं वदन्ति स्म तर्हि संस्कृतम् अस्माकं रक्ते अस्ति कुत्र अस्ति रक्ते रक्ते संस्कृतम् अस्माकं रक्ते अस्ति मुखे नास्ति केवलं तावानेव भेदः संस्कृतं वयं जानीमः यतोहि अस्माकं पूर्वजाः तां भाषां भाषन्ते स्म अतः एषा भाषा अस्माकं रक्ते आगच्छति एव परन्तु मुखे नास्ति तर्हि मुखे कथम् आगमिष्यति भाषणात् आगमिष्यति अतः वक्तव्यं भाषणं कर्तव्यम् एकं तत् गीतमपि अस्ति भाषणं कुरु सम्भाषणं कुरु एवम् अस्ति आयन्तु अत्र पठति इत्यस्य अपठत् इति प्रयोगः अभवत् इतोपि अग्रे सन्ति वाक्यानि अहम् अवसरं ददामि अहं वदामि वदतु अभिलाषा महोदये संबोधने तु महोदये इति भवेत् अभिलाषा महोदये भवती वदतु निर्वाहकः यात्रापत्रं यच्छति निर्वाहकः यात्रापत्रम् अयच्छत् साक्षात् भूतकाल प्रयोगं करोतु खलः सज्जनान् अनिन्दत् आपणिकः पदार्थान् अयच्छत् छात्रः उत्तराणि अस्मरत् सा जलम् अनयत् आम् उत्तमम् अस्तु दिल्लीतः वदति नीना महाभागा जय जिनेन्द्र महोदय आम् जयतु जिनेन्द्रः कर्मकरः स्वच्छताम् अकरोत् सेविका गृहम् अमार्जयत् पिता वस्त्राणि अधरत् चालकः वाहनम् अचालयत् व्यजनम् अभ्रमत् एषा स्यूतं स्थापयत् अस्थापयत् क्रीडापटुः अक्रीडत् शोभनं क्रीडापटुः अक्रीडत् अस्माकम् इदानीं क्रीडापटवः क्रीडन्ति तत्र ओलम्पिक् चलति अनेके जनाः तत्र क्रीडन्ति गतदिवसे विनेश फोगाट महोदया अक्रीडत् अद्य तत्र हॉकी दलम् अक्रीडत् एवं बहवः जनाः क्रीडन्ति पूर्वम् एतावपि एका आसीत्
सा किं तत् किम् अहं विस्मरामि, तत् 10 मीटर् रैफल् शूट् इत्यादिकं मध्ये सा जितवती, अजयत्, है न? मनु अस्मिन् भास्कर किं? मनु भास्कर, हाँ मनु भास्कर हाँ, मनु भाकर, मनु भाकर, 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 मनु भाकरः भाकर। अजयत्, मनु भाकरः अक्रीडत्, मनु भाकरः अजयत्। अस्तु, मनु भाकरः अजयत्, तर्हि भारतम् अजयत्। पश्यन्तु अग्रे। भैया यदि स्तूयम् आम्। अर्थ वदामि कृपया। साधना महोदय किं पृच्छति? स्तूयम् अर्थ वदामि। स्यूतम, स्यूतं, नहीं। एषः स्यूतं, स्यूतम् इत्युक्ते अहं वदामि, अयं स्यूतः, एषः स्यूतः। अस्तु, अहं स्यूतं स्थापयामि इति पश्यति किमस्ति बैग, अत्र? बैग, आम्, बस्ता। तर्हि अहं स्यूतम् अस्थापयम्, महोदयः स्यूतम् अस्थापयत्। भैया जी क्रीडापटुः अर्थं किम्? हाँ, क्रीडायां यः खिलाड़ी, पटुः अस्ति, खेलने में जो चतुर है, स्पेशल खिलाड़ी, खिलाड़ी, खिलाड़ी। है ना, क्रीडकः अथवा क्रीडापटुः भवति। अग्रे कः वदति? मनीषा मोदी महोदया। तत् पाकशालाम् आसीत् पूर्वम्, इदानीं कार्यं जातं, पाकशालायाम् आसीत् महोदय, वदतु। कुक्रः अभासत आम्, अभसत् अभषत्, अभसत वैद्य औषधम अयच्छत् महिला पुष्पाणि अचिनोत गायिका गीतम अगायत नर्तकी अनृत्यत नर्तकी अनृत्यत्। अस्तु, जय तर्हि किं जय किम् जी। अभवत् एवं तत्र जातम्। अस्तु, अद्य एतावत् पर्यन्तं स्थापयामः, अग्रे वयं श्वः पठिष्यामः। पूर्वम् अत्र संवादकार्यक्रमः अपि करणीयः अस्ति, तत्र समयः न्यूनं भवति, अतः अहं 5 निमेषात्मकं संवादं कर्तुम् अत्र इच्छामि। तेन किं भविष्यति, अस्माकं मुखे अपि संस्कृतम् आगमिष्यति। आयन्तु, अभ्यासं कुर्मः, मौखिकम् अभ्यासं कुर्मः। अद्य एकं चिन्तनम् आगच्छति, अहम् एकं विषयं वदामि, किमपि विषयं, लघुविषयमस्ति, सरलमस्ति, तस्मिन् विषये 5 वाक्यानि अथवा 10 वाक्यानि मनसा चिन्तयित्वा वक्तव्यानि। अहं वदामि, यथा जैनधर्मः, अहं जैनधर्मविषये वदामि। जैनधर्मः बहु समीचीनः धर्मः अस्ति। जैनधर्मे 24 तीर्थङ्कराः भवन्ति। ते अस्मान् मोक्षाय उपदेशं कुर्वन्ति अथवा मोक्षस्य उपायं वदन्ति। जैनधर्मः प्रत्येक प्राणिनः रक्षां करोति अथवा प्रत्येक प्राणी मध्ये भगवान् आत्मा अस्ति, जीवात्मा अस्ति इति घोषयति। जैनधर्मस्य लाभः अस्ति यत् वयं दयालुः भवामः अथवा वयं जीवरक्षा तत्पराः भवामः, सर्वेषां महत्त्वं वयं जानीमः। लघुः कीटः अपि भवति चेत् वयं तस्य महत्त्वं जानीमः। अन्यैः धर्मैः अपि वयं श्रेष्ठाः स्मः, यतोहि अस्मिन् धर्मे कुत्रापि मिथ्यात्वं नास्ति, अन्यस्य वञ्चनं नास्ति। धार्मिकक्रियासु जनानां वञ्चनं नास्ति। सर्वे जनाः सरलरीत्या अथवा अल्पधनेन अपि अधनेन अपि, धनं विना अपि धर्मं कर्तुं शक्नुवन्ति। तथा अयं धर्मः अस्ति। एतादृशे धर्मे अहम् आगतवान् अथवा एतादृशं धर्मम् अहं लब्धवान् इति मम महत् सौभाग्यम् अस्ति। अस्माकं गुरूणाम् अपि बहु उपकारः अस्ति यत् ते एनं धर्मं साक्षात् जीवन्ति, अस्मान् प्रेरयन्ति, अस्मान् उपदिशन्ति। अतः तेषां कृते बहु वयम् उपकृताः स्मः। यद्यपि मम भाषणे तु कठिनवाक्यानि आगच्छन्ति, परन्तु भवन्तः सरलवाक्येषु वदन्तु। अस्तु, कः वदिष्यति? अहं नाम वदामि इतः। बहु जातं, न अनेके जनाः तु न वदन्ति एव। परिधि महोदया, भवती संवादं न कृतवती। आम्,
कृपया प्रयासं करोतु, चिन्ता नास्ति। अत्र वयं विशिष्टाः अथवा विशेषज्ञाः न स्म। वदतु। अहम् एकं विषयं ददामि। जैन धर्म में प्रथम तीर्थंकर श्री आदिनाथ जिनेन्द्र आसीत्। आम्, आसीत्, पूर्वमासीत्। आसीत्। हाँ। आम्। तस्य पुत्र श्री बाहुबली जिनेन्द्र प्रथम मोक्ष तस्य पुत्र श्री अनंत वीर्य प्रथम मोक्षगामी मतलब जीव आसीत्। आसीत्। हाँ, आम्, आसीत्। आसीत्। शोभनम्। तस्य द्वे पुत्र्यः द्वे ब्राह्मी पुत्र्यौ। द्वे पुत्र्यौ। आम्। द्वे पुत्र्यो ब्राह्मी सुन्दरी सुंदरी च आसीत्। आस्ताम्। अच्छा, द्वौ आस्तां तो द्वे, अतः आस्तां। भैया शोभनम्। जी जब अग्रे बोलते तो याद नहीं आता। नास्ति चिन्ता, आगमिष्यति। शनैः शनैः सर्वम् आगमिष्यति। इतोपि वदति वा? अहं प्रश्नं करोमि, नास्ति चिन्ता। भवती तत् आदिनाथ भगवतः विषये वदति। भगवतः ऋषभदेवस्य जन्म कुत्र अभवत्? भगवान ऋषभदेवस्य जन्म अयोध्या नगरे अभवत्। शोभनम्। भगवतः ऋषभदेवस्य मोक्षः कुतः अभवत्? भगवान ऋषभदेवस्य मोक्षे कैलाश पर्वते अभवत्। कैलाश पर्वततः अभवत्। शोभनम्। भगवान ऋषभदेवस्य पिता कः? भगवान ऋषभदेवस्य पिता श्री नाभिराय अभवत्। नाभिरायः आसीत्। श्री नाभिरायः आसीत्। भगवान ऋषभदेवः कति कर्माणि उपदिष्टवान्? भगवान ऋषभदेव षट् कर्माणि उपदिष्टवान्। शोभनम्। षट् कर्माणि। भवती षट् कर्मणां नामानि जानाति वा? वदतु। शिल्पकला, वाणिज्य, पश्यन्तु। असिः, असी मसिः, मसी कृषि शिल्प वाणिज्य विद्या, वाणिज्यः, शिल्पम्। कला च शिल्पं च एकमेव अस्ति। एवं कला। विद्या, वाणिज्यं, शिल्पः अथवा शिल्पम्। अस्तु। एवम् अद्य वयम् इतोपि अग्रे किञ्चित् वदितवन्तः। अद्य वयं भूतकालिकप्रयोगं ज्ञातवन्तः। अद्य किं किम् अभवत् भवत्यः एकवारं चिन्तयन्तु। गृहे अद्य किं किम् अभवत्? यथा अहमिति न वक्तव्यम्, अन्यस्य विषये। अद्य मम पुत्रः देवालयम् अगच्छत्। अद्य मम पत्नी भोजनम् अपचत्। अद्य एवमेवम् अभवत्, है ना। जो कुछ भी हुआ आज, उसको स्मरण करके 10 वाक्यानि लिखन्तु, अथवा लेखने कष्टमस्ति चेत् वदन्तु, है ना। यत् सरलं भवति वदन्तु अथवा लिखन्तु अथवा लिखित्वा वदन्तु। यथा कर्तुं शक्नुवन्ति तथा कुर्वन्तु। अत्र अभ्यासपुस्तिकायाम् अहं न ददामि, तत्तु भवत्याः पार्श्वे सन्ति एव। इदानीं भिन्नम् अभ्यासं कुर्मः। अस्तु, विरमामः। समयः जातः। सर्वेभ्यः जयतु जिनेन्द्रः। जयतु जिनेन्द्र। जयतु जिनेन्द्र।